जय मां कुलदेवी। जब जीवन में करियर ठहर जाए, व्यापार में अड़चने आए और हर प्रयास व्यर्थ होने लगे, तब जरूरत होती है उस शक्ति की जो हमारे कुल की रक्षक है। कुलदेवी न केवल हमारे पूर्वजों की साधना है, बल्कि आज भी वो हर कार्य की सिद्धि का आधार है। जो उनकी सच्चे मन से आराधना करता है, उसके लिए असंभव भी संभव हो जाता है। आज प्रस्तुत है एक दुर्लभ स्तोत्र जो करियर, व्यापार और जीवन की हर बाधा को दूर करने में समर्थ है। श्रद्धा से सुने और कुलदेवी की कृपा को अनुभव करें। श्री कुलदेवी व्यापार सिद्धि स्तोत्रम्। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय सौभाग्यं संजय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय सौभाग्यं संजय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवा सुनाशय। सौभाग्यं संजय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवा सुनाशय। सौभाग्यं संजय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवा सुनाशय। सौभाग्यं संजय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा शमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय। सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा। यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा शमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय। सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवी नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरे स्थिरा। यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा शमे त्वं दोषजं सदा। धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम। सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे। त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। मम कार्ये विधायिन्यै सर्वसिद्धिप्रदायिनी कुलदेव्यै नमस्तुभ्यं विघ्ननाशाय ते नमः। व्यवसाये च यत्नेषु कर्मदोषे च बाधके तिष्ठकाले च विप्रत्ये रक्ष मां कुलनायिके। लाभहानेः स्थितिं देवी नित्यं सेवासु नाशय। सौभाग्यं सञ्जय स्वस्मिन् कर्ममूलं प्रकाशय। राष्ट्रेषु वैदेशिकेषु सेवायां च व्यवहृते रक्ष रक्ष महामाये कुलदेवि नमोऽस्तु ते। गृहद्वारे धनक्षये च मित्ररूपेण दारुणे नाशय त्वं विघातान्मे कुलपूज्ये नमोऽस्तु ते। कार्यसिद्धिर्ममास्तु त्वत् कृपया मातरि स्थिरा यत्र यत्र गतिस्तत्र सदा त्वं पालयस्व मां। मौनं वाक्यं विवादं वा क्षमे त्वं दोषजं सदा धनं यशः च मे देहि शत्रुभीतिं विनाशय। सप्तपदी यथा धर्मे शुभदृष्टिः सदा मम सिद्धिं देहि कुलं रक्ष नित्यं त्वां प्रणमाम्यहम्। आयुः आरोग्यम् ऐश्वर्यं कर्मयोगं च देहि मे त्वत्कृपां कुरु मे देवी नमस्ते कुलदेवते। श्री कुलदेवी व्यापार सिद्धि स्तोत्रं श्री कुलदेव्यार्पणमस्तु।